दीरयति मुखं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत् कृपातमहं वन्दे परमानन्दमाधवम् ॐ ससतानि सविंसानि श्लोकनं प्राह केशुः अर्जुनः सप्त पञ्चासं सप्तषष्टिं च सञ्जयं धृतराष्ट्रं श्लोकमेकं गीतायं मानमुच्यते ॐ न तद्भासयति सूर्यो न सशङ्खो न पावकं यद् गत्वा न निवर्तन्ते तथाम परमं मम ममैवांसो जीवलोके जीवभूतः सनातन मनः सष्टनिन्द्रियाणि प्रकृतिं सा निकर्षति शरीरं यत् वाप्नोति यचाप्युत्क्रमति स्वर गृहीते त्वानि सञ्जाति वायुर्गन्धानि वसयात् श्रोत्रं चक्षुः स्पर्शनं रसनं घ्रणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रमन्तं स्थितं व्यापी भुञ्जनं वा गुणन्वितं मिमूढानानुपश्यन्ते पश्यन्ति ज्ञानचक्षुष यतन्तो योगिनश्चैनं ततन्तात्मान्यवस्थितम् यतन्तो प्रकृतात्मान्यो न पश्यन्ते चेतस यदादित्यं गतं तेजो यगत् भासयते किरणं यचन्द्रिमसि यचाग्नि ततेजो विधिमामकम् अमाविश्य च भूतानि धारयाम्यहमोजसा पुष्पामि च सद्भिः सर्वसोम भूत्वा रसात्मक अहं वैश्वानरो भूतं प्राणिनं देहमाश्रिते प्राणपानसमायुक्तं पचाम्यनं चतुर्विधम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्याये योगशास्त्रे श्रीकृष्णार्जुनसंवादे अथ पञ्चदशाध्यायः सम्पूर्णः।